हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 21तमं दिनम्। अस्तु, गतकक्षायाः पुनस्मरणं। तत्र वयं त्रीणि सूत्राणि वयम् अधीतवन्तः। जलां जस् झषि, संयोगन्तस्य लोपः, अलोन्त्यस्य, पुनः तत्र पूर्णां यनादेशप्रक्रियां वयं दृष्टवन्तः। तत्र क्रमशः अत्र इकोनिचि इत्यनेन तत्र दध्यत्र नद्युपरि मध्विति वध्वादेशः पितृच्छारस्य लाकृतिः एतानि रूपाणि सिद्ध्यन्ति इति वयं दृष्टवन्तः। तत्र पुनः झलां जस् झषि इत्यनेन झष् वर्णात् पूर्वं विद्यमानस्य झल् वर्णस्य झष् आदेशः भवति इति वयं दृष्टवन्तः। अत्र झल् इति स्थाने पुनः झष् इति परनिमित्तं, पुनः झष् इति आदेशः। अतः अत्र झष् इति आदेशः भवति इति कारणेन अत्र झष्त्वं भवति इत्यपि तत्र व्यवहारः भवति। तेन अनेन यत् सन्धिकार्यं भवति तत् कार्यं तु झष्ट्वकार्यं, नो चेत् झष्ट्वसन्धिकार्यम् इति उच्यते। अत्र सामान्यतया अस्माकं पूर्वतनेषु पाठेषु झष्ट्वसन्धिः इति अस्माभिः पठितं, तत् एतदेव। तत्र झष्ट्वसन्धौ प्रकारद्वयं भवति। यत्र झष्ट्वं पदस्य मध्ये कदाचित् झष्ट्वं भवति, तथैव पदस्य अन्ते झष्ट्वं भवति। अत्र झलां जस् झषि इत्यनेन पदस्य मध्ये यत् झष्ट्वं भवति तदेव अत्र बोध्यते। पुनः तत्र पदान्ते विद्यमानं झष्ट्वं क्रियमाणं झष्ट्वं तु अग्रिमसूत्रेण वयं ज्ञास्यामः। अत्र तु पदमध्ये झष्ट्वं कथं भवति इति अत्र पठ्यते। अस्तु, इदानीम् अत्र जलां जस् झषि इत्यत्र उदाहरणानि वयं दृष्टवन्तः। तत्र पुनः स्थाने अन्तरतमः इत्यनेन एव तत्र तुल्यतमं वर्णं तत्र स्वीकृत्य स्थापयामः। यथा हकारस्य गकारः, ककारस्य ककारस्य गकारस्य गकारस्य च गकारः एव आदेशः भवति। यतः एतेषां सर्वेषामपि कण्ठः इति उत्पत्तिस्थानं। तद्वत् एव तालुस्थानस्य तथा जकारः, पुनः मूर्धास्थानस्य पुनः डकारः, दन्तस्थानस्य दकारः, औष्ठस्थानस्य बकारः च आदेशाः भवन्ति इति वयं ज्ञातवन्तः। तत्र उदाहरणानि वयं एतादृशं दृष्टवन्तः। तत्र धूक् प्लस् धुम् इत्यत्र दोग्धुम् इति रूपं, पुनः बोध् प्लस् धृ इत्यत्र बोध्रु इति रूपं, पुनः लब् प्लस् ध लब्ध इति रूपं, पुनः मस्जति इत्यत्र मस्जति इत्यत्र मज्जति इति रूपं, पुनः तत्र द्विष् ड्वम् इत्यत्र द्विड्वम् एवं रूपाणि दृष्टवन्तः। पुनः तद्वत् एव प्रज्ञ एतत् रूपमपि तादृशमेव सिद्ध्यति इति वयं दृष्टवन्तः। अत्र इकोनिचि प्रसङ्गे अस्य सूत्रस्य कार्यं किम् अस्ति इति पृच्छामः चेत् तत्र दध्यत्र एवं तत्र दकारद्वयम् अस्माभिः प्राप्तं। कथम् इति चेत् तत्र अनचि च इत्यनेन अनच् परे विद्यमानस्य व्यञ्जनवर्णस्य इत्युक्ते यर् वर्णस्य अचः परं विद्यमानस्य यर् वर्णस्य द्वित्वं भवति इति अनचि च इति सूत्रेण वयं ज्ञातवन्तः। तत्र दध्यत्र यत्र दकारद्वयं प्राप्तं, तत्र झलां जस् झषि इत्यनेन प्रथमदकारस्य झष्ट्वं भवति। अतः दकारादेशः भवति। तेन दध्यत्र एवम् एकं रूपं, पुनः दध्यत्र इति अपरं रूपं। किमर्थं तत्र रूपद्वयमिति चेत् तत्र अनचि च इति एतत् सूत्रं तु वैकल्पिकम् अस्ति इति कारणेन तत्र रूपद्वयं तत्र भवति। पुनः शुद्ध्युपास्यः इत्यत्रापि तादृशमेव। यत्र धकारस्य झष्ट्वे कृते दकारादेशे कृते पुनः तत्र शुद्ध्युपास्यः पुनः शुद्ध्युपास्यः एवं रूपद्वयं तत्र भवति।
पुनः कृष्णः इति एकम् उदाहरणं दृष्टवन्तः. तत्र अस्य सूत्रस्य प्रसक्तिः नास्ति. एवम् उदाहरणानि वयं दृष्टवन्तः. पुनः तत्र तस्मिन्नेव क्रमे संयोगान्तस्य लोपः एतत् सूत्रमपि वयं दृष्टवन्तः. तत्र अस्य सूत्रस्य अर्थः भवति यस्य पदस्य अन्ते संयोगः अस्ति तस्य अन्तिम अल् वर्णस्य लोपः भवति इति अस्य सूत्रस्य अर्थः. तर्हि तत्र कथम् अन्तिमवर्णस्य लोपः भवति इति पृच्छामः चेत् तत्र अलोन्त्यस्य इति सूत्रं वयम् अधीतवन्तः. तेन किं ज्ञायते, षष्ट्या यत्किमपि कार्यं वर्णकार्यम् उच्यते तत् कार्यं तु अन्त्यस्य अल् वर्णस्य भवति इति अनेन सूत्रेण बोध्यते. अतः एतत् सूत्रमपि परिभाषासूत्रं भवति. अतः अत्र सुधी प्लस् उपास्यः, अत्र सुधी इति एकं पदम्, उपास्यः इति एकं पदम्. यद्यपि सुधीपास्यः इति एकं पदमेव स्वीक्रियते अस्माभिः लोके, तथापि शास्त्रे समस्तपदेषु प्रत्येकम् अवयवः अपि एकं पदं भवति. अतः तत्र सुध्युपास्यः इत्यत्र पदद्वयं भवति, सुधी प्लस् उपास्यः. एवं स्थितौ तत्र ईकारस्य यकारादेशः भवति इकोयनचि इत्यनेन सूत्रेण. तेन सुद्यु प्लस् उपास्यः इति स्थितौ तत्र सुद्यु इति एकं पदं भवति. पदस्य अन्ते तत्र संयोगः अस्ति. अतः अस्य संयोगस्य अन्तिम अल् वर्णस्य लोपः अनेन सूत्रेण भवितुम् अर्हति. सुद्यु प्लस् उपास्यः इत्यत्र अन्तिम यकारस्य लोपः अनेन सूत्रेण भवितुम् अर्हति. तेन सुद् प्लस् उपास्यः इति भवेत्. तर्हि तत्र सुदुपास्यः इत्यपि भवितुम् अर्हति. अतः अत्र पश्यामः चेत् एतद् रूपम् असाधु वर्तते, परन्तु अस्य सूत्रस्य प्रसक्तिः अत्र अवश्यं भवति एव. तर्हि तस्य निषेधार्थं तत्र एकं वार्तिकं वयं पठितवन्तः. तद् यणः प्रतिषेधो वाच्यः इति एकं वार्तिकम्. एतेन वार्तिकेन किं भवति, तत्र यत्र यत्र यणादेशः भवति तत्र यदि संयोगान्तस्य लोपः इत्यस्य प्रसक्तिः यणादेशेन भवति तत्र निषेधः करणीयः इति अस्य वार्तिकस्य अर्थः. अत्र पश्यामः सुध्युपास्यः इत्यत्र संयोगान्तस्य लोपः इत्यस्य सूत्रस्य प्रसक्तिः यणादेशे कृते परे एव प्रसक्तिः वर्तते. यणादेशात् पूर्वम् अस्य सूत्रस्य प्रसक्तिः नास्ति. अतः यणादेशेन एव अस्य सूत्रस्य कार्यमत्र भवति इति स्वीकृत्य तत्र यणः प्रतिषेधो वाच्यः इत्यस्य वार्तिकं तत्र प्रवर्तते. तेन अस्य कार्यस्य निषेधः तत्र भवति. तेन एतादृशम् असाधुरूपसिद्धिः न भवति. सुधुपास्यः इति असाधुरूपं, तत् रूपसिद्धिः न भवति. अतः सुध्युपास्यः पुनः सुध्युपास्यः एवं रूपद्वयं तत्र भवति. अस्तु, एतत् वयं ज्ञातवन्तः. अत्र पूर्णां प्रक्रियां पश्यामः चेत् इकोयनचि इत्यस्य सुधी प्लस् उपास्यः, तत्र इकोयनचि इत्यनेन यकारादेशे कृते सुद्यु प्लस् उपास्यः सुद्युपास्यः एतद् रूपं सिद्ध्यति. पुनः अनचिच इत्यस्य प्रसङ्गः तत्र भवति. तेन विकल्पेन रूपद्वयं भवितुमर्हति. एकत्र द्वित्वम् अपरत्र विना द्वित्वं तत्र भवति. एवं सुद्यु प्लस् उपास्यः सुद्यु प्लस् उपास्यः एवं रूपद्वयं तत्र भवति. यत्र रूप द्वित्वं न भवति तत्र कार्यं किमपि न प्रचलति. साक्षात् जलां जश् जषि तत्र न भवति. पुनः साक्षात् संयोगान्तस्य लोपः तत्र सूत्रस्य प्रसक्तिः भवति. पुनः तस्य निषेधः यणः प्रतिषेधो वाच्यः अनेन वार्तिकेन क्रियते. तेन सुध्युपास्यः एवं रूपसिद्धिः भवति. यत्र द्वित्वं भवति तत्र प्रथमदकारस्य दकारादेशः जष्ट्वं भवति, दकारादेशः भवति. कथमिति चेत् झलां जस् जषि इत्यनेन दकारादेशः भवति. पुनः तत्र संयोगान्तस्य लोपः इत्यस्य सूत्रस्य प्रसक्तौ पुनः यणः प्रतिषेधो वाच्यः इत्यनेन वार्तिकेन तस्य निषेधे कृते सुध्युपास्यः एवं रूपं सिद्ध्यति.
अत्र एतावत् स्पष्टमिति मन्ये। इदानीं वयम् एकवारं मूलपाठं वयं दृष्ट्वा वयम् अग्रे सरामः। अस्तु, इदानीम् अच्सन्धि प्रकरणं वयं पठिष्यामः। तत्र प्रथमं सूत्रम् इको एचि इति सूत्रमासीत् अस्माकं लघुसिद्धान्तकौमुद्यां, परन्तु संहितायाम् इत्यपि सूत्रम् अहम् अत्र आनीय योजितवान्, यतः तत् सूत्रम् आवश्यकं भवति इति कारणेन अत्र मया योजितं वर्तते। अतः प्रथमं सूत्रं संहितायां तस्य विवरणम् इत्यधिकृत्य इति सिद्धान्तकौमुद्यां विवरणं दीयते। इत्युक्ते संहितायाम् इति अधिकारः, इतः परं यानि कार्याणि तत्र उच्यन्ते तानि सर्वाणि कार्याणि अपि संहितायाः विषये एव तानि कार्याणि प्रवर्तन्ते इति अर्थः। तत्र लघुविवरणम् एतादृशमेव भवति, इत्यधिकृत्य इति विवरणं दीयते। पुनः तत्र द्वितीयं सूत्रम् इको एनचि। अत्र इकः स्थाने यन् स्यात् अचि संहितायां विषये, एतदेव विवरणं तस्य सूत्रस्य भवति। इकः स्थाने, इक् वर्णस्य स्थाने यन् स्यात्, यन् आदेशः स्यात्, अचि परे, अच् वर्णे परे यन् इकः स्थाने, इक् वर्णस्य स्थाने यन् वर्णादेशः भवति, कदा संहितायां विषये, यत्र संहिता भवति तत्र इकः स्थाने यनादेशः भवति, यदा इक् वर्णः अचि परे भवति। एवं विवरणं दीयते। पुनः तत्र प्रक्रियायाः आरम्भः अत्र दर्शितः भवति। यथा सुधी प्लस् उपास्य इति स्थिते अत्र सन्धिकार्यं न कृतं, सुधी प्लस् उपास्य एतत् पदद्वयम् अत्र स्वीकृतं। पुनः तत्र वयं जानीमः तत्र बहूनि सोपानानि भवन्ति, अतः अत्र उत्तरं साक्षात् व्याख्यायां न दत्तं वर्तते। अतः सुधी प्लस् उपास्य इति स्थिते, एतत् प्रथमं सोपानम् इति स्वीक्रियते। पुनः तत्र षष्ठी स्थाने योग, एतत् सूत्रमपि लघुसिद्धान्तकौमुद्याम् अपरत्र उक्तं वर्तते। एतदपि अत्र आवश्यकमिति कारणेन मया अत्र आनीतम्। अत्र षष्ठी स्थाने योग अनेन अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्या। यत्र यत्र षष्ठी विभक्तेः निर्धारितः अर्थः सम्बन्धः कोऽपि न भवति, तत्र षष्टिः स्थानयुक्तं भवति, अत्र स्थानं बोधयति इति तस्य अर्थः। अतः अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्या। अत्र स्थानं च प्रसङ्गः। अत्र अस्मिन् विषये वयं चिन्तितवन्तः, यत्र प्रसङ्गः नाम तत् अक्षरं नो चेत् सः वर्णः साक्षात् तत्र न प्रवर्तते। वर्णः तत्र यत्र उदाहरणम् इकः प्रसङ्गे यन् स्यात् इत्येवं तत्र स्वीकरणीयम्। इत्युक्ते इकः स्थाने यन् स्यात् इत्यत्र प्रथमम् इक् वर्णः भवति, तस्य अपनयनेन तत्र यणादेशः भवति इति न, तत्र यत्र यत्र इक् वर्णः भवति इक् वर्णस्य अपेक्षया तत्र यन् वर्णः एव भवेत् इति बोधयितुं तत्र प्रसङ्गशब्दः प्रयुज्यते। यत्र इक् वर्णः भवितुम् अर्हति इक् वर्णस्य अपेक्षया तत्र यणादेशः एव तत्र भवति इति बोधयितुं तत्र प्रसङ्गशब्दः प्रयुज्यते। अतः स्थानं च प्रसङ्गः। पुनः तस्मिन् इति निर्दिष्टे पूर्वस्य, एतदपि परिभाषासूत्रं वर्तते। तत्रापि सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम्, एतत् अवगम्यते इति मन्ये। यत्र यत्र सप्तमविभक्त्या निर्देशः भवति, यत्र यत्र सप्तमविभक्त्या निर्देशः भवति, तत्र किमपि कार्यं सूच्यते चेत्, विधीयमानं कार्यं किमपि भवति चेत्, तत् कार्यं तु वर्णान्तरेण अव्यवहितस्य पूर्वस्य वर्णस्य भवति इति ज्ञातव्यं। तथार्थः स्वीकरणीयम्। यत्र यत्र सप्तमविभक्त्या किमपि कार्यं बोध्यते चेत् तत्र तत् कार्यं तस्मात् वर्णात् अव्यवहिततया विद्यमानस्य पूर्वतनवर्णस्य तत् कार्यं भवति इति तत्र अर्थः।
पुनः तस्मादित्युत्तरस्य पुनः पञ्चमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम् पूर्वतनवतेव भवति। यत्र यत्र पञ्चमविभक्त्या यत्किमपि कार्यं सूच्यते तत् कार्यम् अव्यवहिततया विद्यमानस्य परस्य वर्णस्य भवति इति तत्र अर्थः। अतः पञ्चमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम्। एतत् सम्यक् अवगम्यते इति मन्ये। अग्रे तेन किं भवति, इकोयनचि इत्यनेन तत्र इक् यण् अचि एतेषां त्रयाणां प्रत्याहाराणामपि तत्र कीदृशं स्थानं वर्तते, सन्धिकार्ये कीदृशं स्थानं वर्तते इति ज्ञायते। अत्र षष्ठीस्थाने योग इत्यनेन इक् वर्णस्य स्थानी इति भवति। पुनः तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यनेन अच् इति परनिमित्तं भवति। तस्मात् इति उत्तरस्य तेन किमपि अत्र न सूच्यते, परन्तु अग्रे वयं पश्यामः। अत्र तस्मात् इति उत्तरस्य तस्य आवश्यकता, अस्य सूत्रस्य अवगमनेन आवश्यकम्। अस्तु, पुनः अत्र किं ज्ञायते, इकः स्थाने यणादेशः भवति अच् वर्णे परे, एवम् अर्थः लभ्यते एतावता। तत्र पुनः इकः स्थाने यन् भवति चेत् तत्र कः यन् वर्णः कस्य इक् वर्णस्य स्थाने भवति इति प्रश्नः भवति। तदानीम् अन्यदेकं सूत्रम् अवतारयति ग्रन्थकारः, स्थाने अन्तरतमः इति। तत्र प्रसङ्गे सति सदृशतम आदेशः स्यात्। यत्र यत्र इकः स्थाने यन् भवति, एतादृश इको एनचि प्रसङ्गः यत्र भवति तत्र सदृशतमः आदेशः भवति, तुल्यतमः। तर्हि तुल्यत्वं कथं ज्ञायते इति चेत् ययोः वर्णयोः स्थानतुल्यं वर्तते, तर्हि तयोः वर्णयोः सादृश्यं वर्तते इति वक्तुं शक्नुमः। अतः स्थानेन तुल्यतमः आदेशः तत्र भवति इति अत्र स्थाने अन्तरतमः इत्यनेन सूच्यते। प्रसङ्गे सति सदृशतम आदेशः स्यात्। अतः अत्र किं ज्ञातम्, इकः स्थाने यन् भवति इति चेत् इकारस्य यकारः, उकारस्य वकारः, ऋकारस्य रेफः, लकारस्य लकारः, एवम् एते आदेशाः तत्र क्रमशः भवन्ति इति ज्ञातं स्थाने अन्तरतमः इत्यनेन। अतः अत्र प्रथमसोपानं स्वीकुर्मः। सुधी प्लस् उपास्य इति स्थिते सुधी ईकारः प्लस् उपास्य इत्यत्र उकारः, ईकार उकारयोः संहिता तत्र भवति। तेन इकः इक् वर्णः अस्ति, पुनः अच् वर्णः अस्ति, अतः इको एनचि इत्यस्य प्रसङ्गः तत्र भवति। अतः इकारस्य स्थाने अन्तरतमः इत्यनेन यन् प्रत्याहारे विद्यमानः यकारः तत्र आदेशः भवति। तेन सुद्यु प्लस् उपास्य इति जाते। So this is the second step. The first step is सुधी प्लस् उपास्य इति स्थिते पुनः यकार आदेशे कृते सुद्यु प्लस् उपास्य इति जाते। Still the derivation is not yet completed. So it still continues. तत्र पुनः अन्यत् सूत्रं तत्र आगच्छति, अनचि च तेन अचः परस्य यरो द्वे वा स्तोना त्वचि इति। अचः परस्य यरः द्वे वा स्तः न तु अचि। इत्युक्ते यत्र यर्वर्णः अच् वर्णात् परं भवति तथा यर्वर्णात् परम् अच् वर्णः यत्र न भवति तत्र यर्वर्णस्य द्वित्वं वा भवति इति उच्यते। अत्र वा इत्यनेन तत्र विकल्पेन एतत् कार्यं स्वीक्रियते। अत्र यदि वक्तृच्छा अनुसारं तत्र भवति, यदा वक्ता द्वित्वेन वक्तुमिच्छति वक्तुं शक्नोति, यत्र सः न इच्छति तर्हि सः त्यक्तुमपि शक्नोति। अतः अचः परस्य यर्वर्णस्य द्वित्वं भवति, यत्र सः यर्वर्णः अचि परे नास्ति तत्र द्वित्वं भवति विकल्पेन इति अस्य सूत्रस्य अर्थः।
तेन किं भवति सुद्यु प्लस उपास्यः इत्यत्र सुद्यु इत्यत्र उकार धकार यकारः तत्र सन्ति तत्र उकारात् परं यर्वर्णः इत्युक्ते अच् वर्णात् परं यर्वर्णः तस्मात् परं हल् वर्णः अस्ति अच् वर्णः नास्ति अतः तत्र धकारस्य द्वित्वं वा भवेत् तेन एकत्र द्वित्वे कृते सुद्यु प्लस उपास्य इति जाते सो दिस् इस् अनदर् ऑप्शनल फॉर्म यत्र अनचिच इत्यनेन द्वित्वं वयं न इच्छामः तदानीं एतत् सोपानं न भवति नो चेत् एतत् सोपानं तत्र स्वीक्रियते सुद्यु प्लस उपास्यः तत्र धकारद्वयं भवति पुनः अग्रिमं सूत्रं यत्र एतादृशं धकारद्वयं कृतं तत्र झलां जस् झषि इति सूत्रस्य प्रसक्तिः अपि भवितुम् अर्हति कथम् इति चेत् झलाम् अत्र विवरणं सम्पूर्णतया न दत्तम् अत्र एतादृशं दातव्यम् आसीत् इकः स्थाने यन् स्यात् अचि संहितायां विषये एतादृशं तत्रापि जलां स्थाने झष् स्यात् झषि संहितायां विषये एतादृशं विवरणं दातव्यमस्ति परन्तु अत्र इकोयनचि इत्यस्य ज्ञानमस्ति इति कारणेन स्पष्टम् इति ग्रन्थकारेण उक्तं तेन किं ज्ञायते यथा इकोयनचेः अर्थः अस्माभिः अवगम्यते तादृशमेव झलां जस् झषि इत्यस्य अपि अर्थः अवगन्तव्यः यथा जलः स्थाने झस् स्यात् झसि झषि संहितायां विषये एतादृशम् अवगन्तव्यम् तेन किं भवति झल् वर्णस्य झष् आदेशः भवति यत्र झल् वर्णः झष् वर्णात् पूर्वं भवति तेन अत्र पश्यामश्चेत् सुद्यु प्लस उपास्यः इत्यत्र धकारद्वयं तत्र एकः धकारः झल् वर्णः द्वितीयः धकारः झष् वर्णः अतः अत्र परनिमित्तं झष् वर्णः वर्तते तेन झषादेशः भवितुम् अर्हति तेन प्रथमधकारस्य धकारादेशः भवति अत्र एवम् उक्तम् इति पूर्वधकारस्य धकारः अत्र पुनः उदाहरणं वक्तव्यं लेखनीयम् आसीत् तेन परन्तु अस्माभिः अवगम्यते यथा सुद्यु प्लस उपास्यः पुनः अत्र पश्यामश्चेत् अन्यत् सूत्रम् आगच्छति तत्र संयोगान्तस्य लोपः तत्र संयोगान्तं यत् पदं तदन्तस्य लोपः भवति यस्य पदस्य यस्मिन् पदे संयोगः अन्ते भवति तत् पदं संयोगान्तं तादृशं संयोगान्तं यत् पदं भवति तदन्तस्य लोपः भवति तस्य पदस्य अन्तस्य लोपः भवति इत्युक्ते अन्तिमवर्णस्य लोपः भवति तत्रैव अस्माभिः ज्ञातं कथं तत्र संयोगान्तस्य लोपः इत्यनेन पदस्य लोपः भवति वा नो चेत् अन्तिमवर्णस्य लोपः भवति वा आदिवर्णस्य लोपः भवति वा नो चेत् मध्यमवर्णस्य लोपः भवति वा इति प्रसङ्गे सति तत्र अलोन्त्यस्य इति सूत्रम् आयाति तेन किं भवति षष्टिनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति भवति तेन किम् उच्यते यत्र यत्र षष्टिनिर्देशः भवति ततः तत्र वर्णकार्यं किमपि बोध्यते चेत् तत्र तत् कार्यम् अन्तिम अल् वर्णस्य तत् कार्यं भवति इति अस्य सूत्रस्य अर्थः अत्र प्रसङ्गे कथं भवति षष्टिनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् अत्र कार्यं किम् आदेशकार्यम् अतः आदेशः स्यात् इति उक्तमस्ति तेन किं भवति संयोगान्तस्य लोपः इत्यनेन तस्य पदस्य अन्तिमस्य वर्णस्य लोपः भवति इति अर्थः भवति अतः अत्र किम् उक्तमस्ति इति यलोपे प्राप्ते अलोन्त्यस्य इत्यनेन अत्र सुद्युपास्यः नो चेत् सुद्युपास्यः अत्र एतदपि स्वीकर्तुं शक्नुमः एतदपि स्वीकर्तुं शक्नुमः द्वित्र अपि पदस्य अन्ते संयोगः अस्ति अतः संयोगस्य अन्तिम अल् वर्णस्य आदेशकार्यम् अत्र आदेशकार्यं किम् अस्ति लोपः एव आदेशकार्यं यदि अत्र आदेशकार्यं क्रियते तर्हि
किं भवितुम् अर्हति यलोपे प्राप्ते अत्र पश्यतु इति यलोपे प्राप्ते यलोपः तत्र भवितुम् अर्हति इति तत्र उच्यते पुनः तत्र यणः प्रतिषेधो वाच्यः इति वार्तिकं संयोगान्तस्य लोपः इत्यत्रैव भवति तेन यत्र यत्र यणादेशेन संयोगान्तस्य लोपः इत्यस्य प्रसक्तिः भवति तत्र सर्वत्रापि तस्य कार्यस्य निषेधः करणीयः इत्युक्ते तत्र संयोगान्तस्य लोपः एतत् सूत्रं कार्यं न करोति इति अर्थः तेन शुद्ध्युपास्यः तत्र यकारस्य लोपः न भवति यद्यपि यकारलोपे प्राप्ते च तत्र यकारलोपः न भवति यतः यणः प्रतिषेधो वाच्यः इत्यनेन वार्तिकेन तेन एव एतानि रूपाणि अन्ते इकोयचेः उदाहरणत्वेन लभ्यन्ते यथा शुद्ध्युपास्यः मध्वरिः दात्रांशः लाकृतिः अत्र एतद् उदाहरणद्वयमपि अनचि च जलांशि अनेन क्रमेण निष्पादिते रूपे एतद् अत्र अनचि च जलांशि इत्यस्य प्रसक्तिः नास्ति तथापि तत्र रूपचतुष्टयं दत्तं यतः एतानि चत्वारि रूपाणि अपि इक्वनिचेः उदाहरणानि सन्ति अत्र इक्वनिचेः पाठः समाप्यते इति सूचयितुम् अत्र सर्वाणि रूपाणि तत्र एकत्र दत्तानि वर्तन्ते अत्र प्रश्नाः सन्ति वा एनी क्वेश्चन्स् सो फार् एतत् द्वित्वम् ओन्लि ग्रूप्ड् व्यञ्जनाक्षराणि एव भवति न तदेव अनचि च यर् वर्णस्य एव भवति यर् इत्युक्ते हकारं विहाय सर्वे वर्णाः हकारं विहाय बट् जलां जस् कर्तुं न शक्यते न तत्र अवर्गीय व्यञ्जनाक्षराणि तृतीय अक्षरं नास्ति न वर्गं नास्ति कुत्र तत्र जलां यरलव अक्षराणि सन्ति न अवगम्यते नास्ति न अवगम्यते एकम् उदाहरणं ददाति वा तत्र जलां जसि कर्तुं न शक्यते न कुत्र द्वित्वं न तत्रैव कर्तुं आगच्छति चेत् न या इति न शुद्ध्युपास्यः तत्र न तत्र धकारद्वयं कथञ्चित् भवति अनचि च इत्यनेन धकारद्वयं भवति तत्र जलां जसि भवितुम् अर्हति जलां जसि न भवति न धकारद्वयं भवति चेत् तत्र भवितुम् अर्हति यथा द्वयं भवति चेत् तत्र द्वितीयाक्षरं नास्ति परन्तु यकारद्वयम् एकनिमिषं यकारद्वयम् अनचि च इत्यनेन न भवति अत्र अनचि च इत्यनेन धकारद्वयं भवति तेन जलां जश्चेः प्राप्तिः भवति सूत्रं न भवति अत्र नो जलां जश्चि धकारद्वयं यत्र भवति तत्र भवति परन्तु यकारद्वयं भवति चेत् तत्र न भवति परन्तु अनचि च इत्यनेन धकारद्वयमेव भवति यकारद्वयं न भवति अस्तु बट् अनचि च करोति चेत् जलां जसि नित्यं करणीयं न तद् दर्शनीयं तत्र विकल्पेन कर्तुम् आप्शन् अस्ति वा आमां कर्तुं शक्यते विकल्पेन भवितुम् अर्हति खलु उदाहरणम् अत्र इति स्वीकरोतु अत्र इत्यत्र तकारस्य द्वित्वं भवितुम् अर्हति अनचि च इत्यनेन तत्र जलां जश्चेः तत्र प्राप्तिः एव नास्ति बट् इफ् यु आर् लुकिङ्ग् फार् इको एनचि द एक्साम्पल् इस् नदी उपरि तत्र द्वित्वं कर्तुं न शक्यते न किमर्थं न शक्यते द्वित्वं भवितुम् अर्हति दकारद्वयं भवति अनचि च इत्यनेन पुनः तत्र जलां जश् आमां पुनः जलां जश्चि इत्यनेन पुनः प्रथमदकारस्य जष्ट्वं पुनः भवति पुनः तत्र नदी उपरि इत्येव रूपं भवति if you want example where anachi press comes in but jalam jashi doesn't take place the example is what is it
अदि प्लस् उन्नतः स्वीकरोतु। I can take correct. Ati plus unnatam. Correct. Ati plus unnatam, ati unnatam. In that case, the takara doyam can happen because of anachiche, and there are two takaras. There are two prathama varga takaras. So now jalam jashi cannot enter there. तृतीय वर्णं न भवति। आम्, अनचिच प्रवर्तते, तेन तकारद्वयं भवति, अत्युन्नतम् इति भवति। पुनः तत्र प्रथमतकारस्य दकारः न भवति। आमां, तत्र यतः तत्र झष् वर्णः नास्ति अग्रे। नमस्ते महोदय। नमस्ते। अलोन्तस्य सूत्रे लोपः आदेशः भवति इति उक्तम् अस्ति खलु। आदेशः अपि एकः भिन्नः सन्धिकार्यमेव। अत्र आदेशः लोपः द्विकार्यमपि भवति वा? एकस्मिन् सूत्रे आदेशः इति भिन्नः अर्थः। इट् इस् एन् इन्स्ट्रक्शन्, डैरेक्षन्। अत्र एकं स्मर्तव्यं, शास्त्रे लोपकार्यमपि आदेशकार्यमेव। उदाहरणं, यकारस्य अत्र यकारस्य लोपः भवति चेत् यकारस्य स्थाने लोपः तत्र आदेशः भवति इत्येव स्वीकरणीयम्। अतः अत्र शास्त्रे लोपकार्यमपि आदेशकार्यमेव भवति, परन्तु लोके अस्माकं व्यवहारे आदेशः भिन्नः, लोपः भिन्नः इति वयं स्वीकुर्मः, तथा नास्ति शास्त्रे। शास्त्रे लोपकार्यमपि आदेशकार्यमेव। अतः सन्धिकार्येषु वस्तुतः कार्यद्वयमेव भवति, आगमकार्यम् आदेशकार्यमेव। लोपकार्यमपि आदेशे एव अन्तर्भूतं भवति। आम्, yeah, this is some small differences compared to our loka prayogas and shastra prayogas. अस्तु, धन्यवादः। वयं पुनः अग्रिमकक्षायां मिलिष्यामः।